सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। श्रीलक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। श्रीसुन्दराभ्यां नमः। अरुन्धती वसिष्ठाभ्यां नमः। श्री सीतारामाभ्यां नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। मातृभ्यो नमः। पितृभ्यो नमः। अतिथिदेवो भव। आचार्यदेवो भव। सर्वेभ्यो सर्वगुरुभ्यो वेदविदिभ्यो महाजनेभ्यो नमो नमः। अपवित्रः पवित्रो वा सर्वाणि यजामहे। स्मरे पुण्डरीकाक्ष स्वभाभ्यारन्तर्शुचिः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। आचम्या प्राणाना आचम्या केशवाय नमः। नारायणाय नमः। माधवाय नमः। गोविन्दाय नमः। विष्णवे नमः। मधुसूदनाय नमः। त्रिविक्रमाय नमः। वामनाय नमः। श्रीधराय नमः। ऋषिकेशाय नमः। पद्मनाभाय नमः। दामोदराय नमः। सङ्कर्षणाय नमः। वासुदेवाय नमः। प्रद्युम्नाय नमः। अनिरुद्धाय नमः। पुरुषोत्तमाय नमः। दोक्षजाय नमः। नारसिंहाय नमः। अच्युताय नमः। जनार्दनाय नमः। उपेन्द्राय नमः। हरये नमः। श्रीकृष्णाय नमः। श्रीकृष्ण परब्रह्मणे परमात्मने नमो नमः। उत्तिष्ठन्तोः भूतपिशाचाः एते भुवि द्वारका एतेषां।